ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु हनु हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु हनु हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु हनु हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु हनु हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु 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 हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु हनु हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु हनु हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु हनु हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु हनु हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा। ॐ हनु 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 हनुमते नमः। ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः। रं
रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु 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 हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु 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 हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः
रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु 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 हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु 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 हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं
रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः
रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु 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 हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अञ्जनीपुत्र अञ्जनेय मम सहाय कुरु स्वाहा ॐ हनु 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 हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते
नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु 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 हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु हनु हनुमते नमः ॐ ह्रां ह्रीं ह्रूं ह्रीं ह्रूं ह्रः श्री हनुमन्ते नमः रं रामभक्तहं हनुमन्ता सर्वसिद्धिप्रदः सर्वसङ्कटादिनाशकः अंजनीपुत्र अंजनेय मम सहाय कुरु कुरु स्वाहा ॐ हनु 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 हनुमते नमः।